अथ घोरकष्टोद्धरणस्तोत्रम् प्रारम्भ। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रयानुग्रहं पूर्णराते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोरकष्टोद्धरण स्तोत्रम् सम्पूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदन्यम्।
त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम् त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते
श्लोक पंचक में तद्यो लोक मंगल वर्धनम प्रपठे नियतो भक्त्या स श्री दत्त प्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोक मंगल वर्धनम प्रपठे नियतो भक्त्या स श्री दत्त प्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते
घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्त प्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता पितोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं
सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्री दत्त प्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्री दत्त प्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते
घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता पितोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोरकष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता पितोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता।
कुर्वात्रयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते त्वं नो माता त्वं पिता तोधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदन्यम् त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोर कष्टोद्धरण स्तोत्रम् संपूर्णम्।
श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहिं भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते। घोरात् कष्टात् उद्धरास्मान् नमस्ते। श्लोक पंचक में तद्यो लोकमंगलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीमद् वासुदेवानंद सरस्वती विरचितम् घोरकष्टोद्धरण स्तोत्रम् सम्पूर्णम्।